प्रथमं तु महाज्वालो द्वितीयं तूग्रकेसरी। तृतीयं वज्रदंष्ट्रश्च चतुर्थं तु विशारदः। पञ्चमं नारसिंहश्च षष्ठः कश्यपमर्दनः। सप्तमो यातु हन्ता चाष्टमो देववल्लभः। नवप्रह्लादवरदो दशमोऽनन्तहस्तकः। एकादशो महारुद्रो द्वादशो दारुणस्तथा। द्वादशैतानि नामानि नृसिंहस्य महात्मनः। मन्त्रराज इति ज्ञातं सर्वपापविनाशनम्। क्षयापस्मारकुष्ठादि तापज्वरनिवारणम्। राजद्वारे महाघोरे सङ्ग्रामे च जलान्तरे। गिरिगह्वर अरण्ये।